श्रीहरये नमः। दशगा 86 साल्वादिवधं महाभारतयुद्धं। वृत्तं श्रद्धरा। साल्वो वैष्मी विवाहे यदुबलविजित चन्द्रचूडाग्निमानं विन्दन् सौभं समाये त्वयि वसति कुरून् त्वत्पुरीमभ्यवाञ्छीद्। प्रद्युम्नस्तं निरुन्दन् निखिलयदुबडैः न्यग्रहीदुग्रवीर्यं तस्यामात्यं द्युमन्तं व्यजनि च समरः सप्तविंशत्यहान्तः। तावत्त्वं रामशाली त्वरितमुपगतः खण्डितप्रायसैन्यं सौभेशं तं न्यरुन्ताः स च किल गदया शार्गम् अभ्रंशयत्ते। मायातातं व्यहिंसीद् अभि तव पुरतः तत्त्वया भीक्षणार्थं नाज्ञायीत्याहुरेके तदिदमवमतं व्यास एव न्यषेधीद्। क्षिप्त्वा सौभं गदाचूर्णिदमुदगनिदौ मङ्क्षुसाल्वी विचक्रे न्योत्कृत्य दन्तवक्त्रः प्रसभमभिपतन् अभ्यमुञ्जद्गदां ते। कौमोदक्याहतोऽसौ अपि सुकृतनिधिः चैद्यवत्प्राबदैक्यं सर्वेषामेष पूर्वं त्वयि धृतमनसा मोक्षणार्थोऽवतारः। त्वय्यायाते धजाते किल कुरु सदसि द्यूतके संयतायाः क्रन्दन्त्या याज्ञसेन्याः सकरुणमकृताः चेलमाला अनन्ता। अन्नान्दप्राप्त सर्वांशज मुनि चकित द्रौपदी चिन्तितोऽथ प्राप्त शाकान्नमश्नन् मुनिगणमकृताः तृप्तिमन्दं वनान्दे। युद्धोद्योगे तमन्द्रे मिलति सति वृतः फल्गुनेन त्वमेकः कौरव्ये दत्तसैन्यः करिपुरमगमो दूत्यकृत् पाण्डवार्तं। भीष्मद्रोणादिमान्ये तव खलु वचने धिक्कृते कौरवेण व्यावृण्वन् विश्वरूपं मुनिसदसि पुरीं क्षोभयित्वा गतो भूः। जिष्णोस्त्वं कृष्ण सूतः खलु समरमुखे बन्धुगाते दयालु खिन्नं तं वीक्ष्य वीरं किमिदम् अयि सखे नित्य एकोऽयम् आत्मा को वध्यः कोऽत्र हन्ता तदिह वदभियं प्रोज्य मय्यर्पितात्मा। धर्म्यं युद्धं चरेति प्रकृतिम् अनयताः दर्शयन् विश्वरूपं भक्तो तं सेत भीष्मे तव धरणिभरक्षेपकृत्यैकसक्ते नित्यं नित्यं विबिन्दत्ययुधसमधिगं प्राप्तसादे च पार्थे। निःशस्त्रत्वप्रतिज्ञा विजहदरिवरं धारयन् क्रोधशाली वाधावन् प्राञ्जलिं तं नतशिरसमतो वीक्ष्य मोदादापागाः। युद्धे द्रोणस्य हस्तिस्थिररणभगदत्तेदिदं वैष्णवास्त्रं वक्षस्यादत्त चक्रस्थगितरविमहाः प्रार्थयत् सिन्धुराजं। नागास्त्रे कर्णमुक्ते क्षितिम् अवनमयन् केवलं कृत्तमौलिं तत्राभिपार्तं किमिव न हि भवान्
पाण्डवानाम् अकार्षीद्। युद्धादौ तीर्थगामी स खलु हलधरो नैमिषक्षेत्रमृच्छन् अप्रत्युत्थायि सूतक्षयकृत् अतः सुतं तत्पदे कल्पयित्वा यज्ञघ्नं बल्वलं पर्वणि परिदलयन् स्नाततीर्थोरणान्ते सम्प्राप्तो भीमदुर्योधनरणम् अशमं वीक्ष्य यातः पुरीं ते संसुप्त द्रौपदेयक्षपणहदधियं द्रौणिमेत्य त्वदुक्त्या तन्मुक्तं राममस्त्रं समहृतविजयो मौलिरत्नं च जह्रे उच्चित्यै पाण्डवानां पुनरभिचविशत्युत्तरागर्भमस्त्रे रक्षन्नङ्गुष्ठमात्रः किल जठरमगाः चक्रपाणिर्विभो त्वं धर्मौघं धर्मसूनोरभिदददखिलं छन्दमृत्युः स भीष्मः त्वां पश्यन् भक्तिभूम्नैव हि सपति ययौ निष्कलब्रह्मभूयं संयाज्याथाश्वमेधैः त्रिभिरतिमहितैः धर्मजं पूर्णकामं सम्प्राप्तो द्वारकां त्वं पवनपुरपते पाहि मां सर्वरोगात्। गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिलगुरो भगवन्नमस्ते। दशक 87 कुचेलवृत्तम्। वृत्तं वंशस्थम्। कुचेलनामा भवतः सतीत्यता गतः स सान्दीपनिमन्दिरे द्विजः त्वदेकरागेण धनादिनिस्पृहो दिनानि निन्ये प्रशमी गृहाश्रमी समानशीलाभि तदीयवल्लभा तथैव नो चित्तजयं समेयुषी कदाचिदूचे बत वृत्तिलब्धये रमापदी किं नः सखा निषेव्यते इतीरितोऽयं प्रियया क्षुधार्तया जुगुप्समानोऽपि धने मदावहे तदा त्वदालोकन कौतुकाद्ययौ वहन् पडान्ते पृथुकानुपायनं गतोऽयमाश्चर्यमयीं भवत्पुरीं गृहेषु शैव्या भवनं समेयिवान् प्रविश्य वैकुण्ठमिवापनिर्वृतिं तवातिसंभावनया तु किं पुनः प्रपूजितं तं प्रियया च वीजितं करे गृहीत्वा कथयः पुरा कृतं यदिन्दनार्थं गुरुदारचोदितैः अपर्तुवर्षं तदमर्षिकानने त्रपाजुषोऽस्मात् पृथुकं बलाथत प्रगृह्य मुष्टौ सकृदाशिदे त्वया कृतं नन्वियतेति सम्भ्रमाद् रमा किलोपेत्य करं रुरोधते भक्तेषु भक्तेन समानिदस्त्वया पुरीं वसन्ने गणिशां महासुखं बतापरेद्युर्द्रविणं विना ययौ विचित्ररूपस्तव कल्वनुग्रहः यदि हयाचिष्यम् अदास्यदच्युतो वदामि भार्यां किमिति व्रजन्नसौ त्वदुक्तिलीलास्मिदमग्नदी पुनः क्रमादपश्यन्मणिदीप्रमालयं किं मार्गविभ्रंश इति भ्रमन्क्षणं गृहं प्रविष्टः स ददर्श वल्लभा सखीपरीता मणिहेमभूषिता बुबोध च त्वत्करुणां महाद्भुतां सरत्नशालासु वसन्नपि स्वयं समुन्नमद्भक्तिभरोऽमृतं ययौ त्वमेव मापूरिद भक्तवाञ्छितो मरुत्पुराधीश हरस्व मे गतान्
गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिलगुरो भगवन्नमस्ते। दशका 88 सन्तानगोपालं वृत्तं स्रग्धरा and others। प्रागेवाचार्यपुत्राहृति निशमनया स्वीयषट्सूनुवीक्षा काङ्क्षन्त्या मातुरुक्त्या सुतलभुवि बलिं प्राप्य तेनार्चितस्त्वं दादुशापात् हिरण्यान्वितकशिपु भवान् शौरिजान् कंसभग्ना आनीयैनान् प्रदर्श्य स्वपदमनयताः पूर्वपुत्रा मरीचेः। श्रुतदेव इति श्रुतं द्विजेन्द्रं बहुलाशं नृपतिं च भक्तिपूर्णं युगपत्वमनुग्रहीतु कामो मिथिलां प्रापिततापसै समेतः। गच्छन् द्विमूर्तिरुभयो युगपन्निकेतम् एकेन भूरि विभवै विहितोपचारः अन्येन तद्दिनवृदैश्च फलौदनाद्यैः तुल्यं प्रसीदित ददादच्च मुक्तिमाभ्या। भूयो दद्वारवत्या द्विजतनयमृतिं तत्प्रलाभानभित्वं को वा दैवं निरुन्द्या इति किल कथयन् विश्ववोढाप्यसोढाः। जिष्णोर्गर्वं विनेतुं त्वयि मनुजधिया कुण्ठितां चास्य बुद्धिं तत्त्वारूढां विधातुं परमतमपदप्रेक्षणेनेति मन्ये। नष्टाष्टास्य पुत्राः पुनरभितवत्तुपेक्षया कष्टवादः स्पष्टो जातो जनानाम् अथ तदवसरे द्वारकामापपार्थः। मैत्र्या तत्रोषितोऽसौ नवमसुतमृतौ विप्रवर्यप्ररोदं श्रुत्वा चक्रे प्रतिज्ञाम् अनुबहृतसुतः सन्निवेक्ष्ये कृशाणुम्। मानीसत्त्वामपृष्ट्वा द्विजनिलयगतो बाणजालैर्महास्त्रैः वृन्तानः सूतिगेहं पुनरपि सहसा दृष्टनष्टे कुमारे। यां यामैन्द्रीं तथान्याः सुरवरनगरीर्विद्यया साध्य सद्यो मोघोद्योगः पतिष्यन् हुतभुजि भवता सस्मितं वारितोऽभूत्। सार्धं तेन प्रदीची दिशमतिजविना स्यन्दनेनाभियातो लोकालोकं व्यतीतः तिमिरपरमथो चक्रधाम्ना निरुन्धन्। चक्रांशुक्लिष्टदृष्टिं स्थितमथ विजयं पश्य पश्येदि वारा पारे त्वं प्राददर्शः किमपि हि तमसा दूरदूरं पदं ते। तत्रासीनं भुजङ्गादिवशयनतले दिव्यभूषायुधाद्यैः आवीतं पीतचेलं प्रतिनवजलदश्यामलं श्रीमदङ्गम्। मूर्तीनामीशितारं परमिगतिसृणा एकमर्थं श्रुतीना त्वामेव त्वं परात्मन् प्रियसखसहितो नेमितक्षेमरूपम्। युवामामीव द्वावधिकविवृतान्दर्हिततया विभिन्नौ सन्त्रष्टुं स्वयमहमहर्षं द्विजसुतान् नयेदं द्रागीतान् इति खलु वितीर्णान् पुनरमुन् द्विजायादायादाः प्रणुतमहिमा पाण्डुजनुषा। एवं नानाविहारैः जगदभिरमयन् वृष्णिवंशं प्रपुष्णन् ईजानो यज्ञभेदैः अतुलविहृतिभिः प्रीणयन्नेन नेत्राः। भूभारक्षेपदम्बाद् पदकमलजुषा
मोक्षणायावतीर्णः पूर्णं ब्रह्मैव साक्षात् यदुषु मनुजदारूषिदस्त्वं व्यलासि प्रायेण द्वारवत्याम् अवृतदयित्तदा नारदस्त्वद्रसार्धः तस्मालेभे कदाचित् खलु सुकृतनिधिः त्वत्पिता तत्त्वबोधम् भक्तानामग्रयायी स च खलु मतिमान् उद्धवस्त्वत्तयैव प्राप्तो विज्ञानसारम् सखिलजनहितायाधुनास्ते बदर्या सोऽयं कृष्णावतारो जयति तव विभो यत्र सौहार्दभीति स्नेहद्वेषानुराग प्रभृतिभिरतुलैः आश्रमैर्योगभेदैः आर्तिं तीर्त्वा समस्ताम् अमृतपदमगुः सर्वतः सर्वलोकाः सत्वं विश्वार्तिशान्त्यै पवनपुरपते भक्तिपूर्त्यै च भूयाः गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिलगुरो भगवन्नमस्ते। दशका 89 वृकासुरकथा भृगुपरीक्षणं वृत्तं शिखरिणी and others। रमा जाने जाने यदि तव भक्तेषु विभवो न सद्यः सम्बध्यः तदिह मदकृत्वा अशमिना प्रशान्तिं कृत्वैव प्रदिशसि तदक्काममखिलं प्रशान्तेषु क्षिप्रं न खलु भवदीये च्युतिकदा सद्य प्रसादरुषितान् विधिशङ्करादि केचिद् विभो निजगुणानुगुणं भजन्तः भ्रष्टा भवन्ति बद कष्टमदीर्घदृष्ट्या स्पष्टं वृकासुर उदाहरणं किलास्मिन् शकुनिजः स तु नारदमेकदा त्वरिततोषमपृच्छदधीश्वरं स च दिदेश गिरीशमुपासितुं न तु भवन्तमबन्धुमसाधुषु तपस्तप्त्वा घोरं सकलु कुपितः सप्तमदिने शिरश्चित्वा सद्यः पुरहरमुपस्थाप्य पुरतः अतिक्षुद्रं रौद्रं शिरसि करधानेन निधनं जगन्नाथाद्वौव्रे भवति विमुखानां क्व शुभदीः मोक्तारं बन्धमुक्तो हरिणपतिरिव प्राद्रवत्सोतरुद्रं दैत्याद्भीत्यास्मदेवो दिशि दिशि वलते पृष्ठदो दत्तदृष्टिः तूष्णीके सर्वलोके तव पदमधिरोक्ष्यन्तमुद्वीक्ष्य शर्वं दूरादेवाक्रदस्त्वं पडुवडुवपुषा तस्तिषे दानवाय भद्रं ते शाकुनेय भ्रमसि किमधुना त्वं पिशाचस्य वाचा सन्देहश्चेन्मदुक्तौ तव किमु न करोष्यङ्गुलीमङ्गमौलौ इत्थं त्वद्वाक्यमूढः शिरसि कृतकरः सोपदच्छिन्नपादं भ्रंशो ह्येवं परोपासितुरपि च गतिः शूलिनोऽपि त्वमेव भृगुं किल सरस्वती निकटवासिनस्तापसाः त्रिमूर्तिषु समादिशन् अधिकसत्त्वतां वेदितुम् अयं पुनरनादरात् उदितरुद्धरोषि विधौ हरे बिजजिहिंसिषौ गिरिजयादृते त्वामगाद् सुत्तं भ्रमाङ्गभुवि पङ्कजलोचनं त्वा विप्रे विनिघ्नति पदेन मुदोदितस्त्वं सर्वं क्षमस्व मुनिवर्य भवेत् सदा मे त्वत्पादचिह्नमिह भूषणमित्यवादीः निश्चित्य ते च सुदृढं त्वयि बद्धभावाः सारस्वता मुनिवरा दधिरे विमोक्षं
त्वामेवमच्युत पुनच्युतिदोषहीनं सत्त्वोच्चयैकतनुमेव वयं भजामः। जगत्सृष्ट्यादौ त्वा निगमनिवहैर्वन्दिभिरिव स्तुतं विष्णो सच्चित् परमरसनिर्द्वैतवपुषं परात्मानं भूमन् पशुपवनिता भाग्यनिवहं परीतापश्रान्त्यै पवनपुरवासिं परिभजे। गोपिका जीवनस्मरणं गोविन्द गोविन्द। नारायण अखिल गुरो भगवन्नमस्ते। दशका 90 विष्णु महत्वम वृत्तं मालिनी and others। भृगभृगुमुनिमोहिन्यम्बरीषादिवृत्तेषु अयि तव हि महत्वं सर्वशर्वादिचैत्रं स्थितमिह परमात्मन् निष्कलार्वागभिन्नं किमपि यदवभातं तद्विरूपं तमैव। मूर्तित्रयेश्वर सदाशिव पञ्चकं यद् प्राहुपरात्मवपुरेव सदाशिवोऽस्मिन् तत्रेश्वरस्तु सविकुण्ठपदस्त्वमेव त्रित्वं पुनर्भजसि सत्यपदे त्रिभागे। तत्रापि सात्विकतनुं तव विष्णुमाहुः दाता तु सत्त्वविरलो रजसैव पूर्णः सत्त्वोत्कटत्वमपि चास्ति तमो विकारच्चेष्टाधिकं च तव शङ्करनाम्नि मूर्तौ। तं च त्रिमूर्त्यधिगतं परपूरुषं त्वां सर्वात्मनापि खलु सर्वमयत्वहेतोः शंसन्त्युपासनविधौ तदपि स्वदस्तु त्वद्रूपमित्यधिदृढं बहुना प्रमाणम्। श्रीशङ्करोऽपि भगवान् सकलेषु तावद् त्वामेव मानयति यो न हि पक्षपाती त्वन्निष्टमेव स हि नामः सहस्रकादि व्याख्या भवस्तुतिपरश्च गतिं गतोऽन्ते। मूर्तित्रयातिगमुवाच च मन्त्रशास्त्रस्यादौ कलाय सुषमं सकलेश्वरं त्वां ध्यानं च निष्कलमसौ प्रणवे खलूक्त्वा त्वामेव तत्र सकलं निजगादनान्यम्। समस्तसारे च पुराणसङ्ग्रहे विसंशयं त्वन्महिमैव वर्ण्यते त्रिमूर्तियुक् सत्यपदत्रिभागतः परं पदं ते कथितं न शूलिनः। यद्ब्राह्मकल्पैः भागवतद्वितीयस्कन्धोदितं वपुरनावृतमीशदात्रे तस्यैव नाम हरिशर्वमुखं जगाद श्रीमाधव शिवपरोऽपि पुराणसारी। ये स्वप्रकृत्यनुगुणा गिरिशं भजन्ते तेषां फलं हि दृढयैव तदीयभक्त्या। व्यासो हि तेन कृतवानधिकारी हेतोः स्कान्दादिकेषु तव हानिवजोऽर्थवादैः। भूतार्थकीर्तिरनुवादविरुद्धवादौ त्रेधार्थवादगतयः खलु रोचनार्थाः स्कान्दादिकेषु बहवोऽत्र विरुद्धवादाः त्वत्तामसत्त्वपरिभूत्युपशिक्षणाद्याः। यत्किञ्चिदप्यविदुषापि विभो मयोक्तं तन्मन्त्रशास्त्रभजनाद्यपि दृष्टमेव। व्यासोक्तिसारमय भागवतोपगीत क्लेशान् विदूय कुरु भक्तिभरं परात्मन्। गोपिका जीवनस्मरणं गोविन्द गोविन्द। नारायण अखिल गुरो भगवन्नमस्ते।